पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। కుశలమా? వదతు. శాంతి మహోదయ అల్పాహారం కరోతి వా? వదతు వదతు మ్యూట్. शिरीषा महोदय, मम नाम मैत्रेयी। नमस्कारः। నమస్కారः మహోదయ. నగరం కిం? हैदराबादः। भवती गृहं कः अस्ति? మీరట్ నగరే అస్తి. मीरट्। उत्तर प्रदेश दिल्ली नगर समीपे। भवती गृहिणी वा? आमा आम भवती कार्य करोति कार्यालय में? का? भवती कार्यालये कार्य करोति? आम्। किं कार्यालयं? कार्यालय नाम किं? मैत्रेयी महोदये? कार्यालय नाम किं? मम गृहिणी। भवतु? गृहिणी। अहं गृहिणी। गृहकार्यं करोति वा? करोमि। अस्तु। अल्पाहारं खादति या? खादामि। अप्पे खादामि। अहं करोति। क्या खादति? न खादामि। अच्छा, करोति अपि। ये सर आप इसमें सर टाइम लगेगा, थोड़ा सा इन्फॉर्मेशन लगेगा, डीलर को कन्विंस करना पड़ेगा, पहले बात कर लीजिए। ये थर्ड पार्टी लैंड है सर एक्चुअली। भवती स्वग्राम कः? मम स्वग्रामं
ఏలూరు ఏలూరు. విజయవాడ సమీపే ఏలూరు. Um, మమ స్వగ్రామ పాలకొల్లు. महोदये ह्यः संस्कृत शिक्षण अस्ति वा नास्ति वा? ह्यः संस्कृत शिक्षण अस्ति वा नास्ति वा? अस्ति वा? कः? किञ्चित् अस्ति, किञ्चित् अस्ति, మమ కించిత్ అస్తి. కాదు, రేపు క్లాస్ ఉంటుందా అని అడుగుతున్నా. న జానామి. శనివాసరే అధ్యాపకే పూచామి. పృచ్ఛామి. विजय कुमारी महोदये. नमस्कारं महोदये. नमस्कारः. विजय गारु नमस्कारं. भवत्याः समीपे किमस्ति? मम समीपे कूपी अस्ति, पेटिका अस्ति, आसन्दः अस्ति, पुस्तकम् अस्ति, लेखनी अस्ति. एते का? एषा का? ఏషా అక్కడ ఏమిటి కదా? ఏషా అంటే దూరం వాటికే కదా అంటాం. దగ్గర వాటికి, ఏషా దగ్గర వాటికి, దగ్గర వాటికా. ఓ సారీ. ఏషా శాటికా. మారీనా క్షమ్యతాం. ఓకేనా అస్తు. ఆంగ్ల భాషాన సంస్కృత భాషాయాం వదతు. ఏషా సమీపే. ఏషా.
पृच्छन्तु गीतं गायामि वा? गीतं गायामि। प्रथमं कः पृच्छति? परिचयं करोतु। मम नाम विजय शिरीषा मम नाम विजयकुमारी महोदये नमस्कारः। भगिनी वदतु, पृच्छतु। मम नाम पृच्छतु विजयकुमारी भगिनी महोदये नमस्कारः। सम्भाषणं वदतु। वदामि। मम नाम शिरीषा। मम गृहे मीरट् नगरे अस्ति। अहं गृहिणी। त्रिका भवती एकादश भवती गृहिणी वा, उद्योगिनी वा, कार्यं करोति वा, बैंक आफीसर् वा? वदतु। अहं गृहिणी। अहं गृहिणी। अहमपि गृहिणी। मम पुत्रिका चतुर्थकक्षा पठति। मम पति भारत पेट्रोलियम कार्यालये कार्यं करोति। विजयकुमारी भगिनी परिचयं वदतु। मम परिचयं, मम नाम झांसी राणी। अहं गृहिणी। अहं गुंटूरु नगरे निवसामि। अहं BA पठितवती। इदानीं संस्कृतसम्भाषणे शिबिरे अस्मि। भाषणे शिबिरे अस्ति। शिबिरे अस्मि। अन्यः परिचयं वा, व्याकरणं वा, सम्भाषणं करोतु। एकवचनं वा, बहुवचनं वा? दोषाः। अहम् अद्य प्रातःकाले 5:00 उत्तिष्ठामि। अनन्तरं संस्कृतपाठं पठामि। उत्तमम्। अद्य मम पुत्रः कार्यालयं गच्छति। मम पुत्रः बहिः गतवान्। क्षीरं क्रीणामि, तक्रं क्रीणामि, शाकानि क्रीणामि, क्रीणाति। मम पुत्रः क्रीणाति, अहं क्रीणामि। क्रीणाति। मम पुत्रः क्रीणाति, अहं क्रीणामि। बहुवचनपदानि पठामः वा? महोदये। पठति, पठन्ति, पठामि, पठामः। अत्र खादति, खादन्ति, खादामि। नमस्कारं महोदय। नमस्कारं सर्वेभ्यो नमस्कारः। महोदय नमस्कारः महोदय। नमस्कारं महोदय। नमस्कारः महोदय। नमस्कारः महोदय। अत्र अभ्यासं मास्तु, सम्भाषणं करोतु।
అంటే నాకెందుకు నవ్వొచ్చిందంటే ఎక్కడికో బయటికి వెళ్ళి ఏదో ఫంక్షన్కో ఎవరి ఫ్రెండ్స్ ఇంటికో వెళ్ళి అక్కడికి వెళ్ళి పఠతి పఠంతి పఠామి పఠామహ అన్నట్టుగా అనిపించింది నాకు. సంభాషణకు వచ్చిన తర్వాత సంభాషించకుండా మీరు పఠతి పఠంతి అంటే ఎట్లా? అస్తు సంభాషణం కరోతు. पृच्छन्तु अत्र श्रीहर्षिता महोदये अस्ति. महोदय किं कृतवती? अल्पाहारं करोति वा? आं महोदय। उत्तमं. साकेत्रां महोदय नमस्कारः. नमस्कारः महोदय। जतिन् साई महोदय नमस्कारः. नमस्कारः महोदय। अस्तु, गृहकार्यं करोति वा? आं गृहकार्यं करोति। करोति वा? प्रेषयति वा गृहकार्यं? अल्पाहारं गृहकार्यं प्रेषयति वा? కరపత్రం చూడాలి. ప్రేషయతి అంటే పంపించేవా? గృహకార్యం ప్రేషయతి వా? అస్తు. महोदये శాంతి. अहं गृहकार्यं न करोति। अस्तु, उत्तमं. किञ्चित् उत्तममस्ति. न महोदय, ह्यः बन्धुजने आगच्छति बन्धुजनाः. अस्तु, जनाः। चिन्ता नास्ति. अस्तु महोदय महोदय नमस्कारः. अहं प्रेषयति गृहकार्यं प्रेषयति आम् आम्, प्रेषयामि। उत्तमं. शान्ति वाराणसी महोदय नमस्कारः. चंद्रकला नमस्कारः महोदये। नमस्कारः महोदये। मैत्रेयी महोदय मैत्रेयी मम नाम मैत्रेयी अस्तु। नमस्कारः महोदय. नमस्कारः महोदय। मम नाम चन्द्रकला। चंद्रकला नमस्कारः महोदय. चंद्रकला इत्युक्ते चंद्रस्य कला वा कलायुक्त चंद्रः वा? कला सहित चंद्रः वा चंद्रस्य कला वा? कला सहित न एवं न भवति. कला इति स्त्रीलिङ्गं, चंद्रः इति पुंलिङ्गम्, अतः चंद्रस्य कला इति. चंद्रस्य कला, कलाचंद्रः इत्युक्ते पुंलिङ्गः. चंद्र कलाचंद्रः इति अपि उत्तमनामं भवति. कलाचंद्रः इत्युक्ते कलायुक्तचंद्रः, सुन्दरः. कलायुक्त कलासहितचंद्रः सुन्दरः इति कलाचंद्रः, नो चेत् चंद्रकला अस्ति. लक्ष्मी पद्मजा महोदये नमस्कारः. श्रीलता महोदये, रामलक्ष्मी, पद्मप्रिया महोदये नमस्कारः. नमस्कारः महोदय। पद्मप्रिया महोदये कथमस्ति? महोदय। गृहकार्यं करोति वा? आं महोदय करोति। प्रेषयति वा? न प्रेषयति, प्रेषयामि। अस्तु, प्रेषयतु. उत्तमम्. भवती कुत्र निवसति पद्मप्रिया महोदये? अहं भाग्यनगरे निवसामि। भाग्यनगरे अशोकनगर। अशोकनगर कुत्र अस्ति? अहं न जानामि. बीरंगुडा। आम्,
बीरमगुड इत्युक्ते चन्दानगर् चन्दानगर् BHEL BHL तत्र अस्तु अस्तु बीरमगुड उत्तमम् देविका महोदये नमस्कारः नमस्कार महोदय नमस्कारः कुशलं वा महोदय कुशलं वा कुशलं वा कुशलं महोदय కుశలిని వా ఇక్కడ పొద్దున్న లేచి కూడా విన్నాను నేను అంటే ఇప్పుడు సంభాషణ సమయంలో కూడా విన్నాను నేను అక్కడ ఎప్పుడు కూడా మనకి అనుమానం వస్తుంది ఎట్లా అనాలి ఆ పదాన్ని అని చెప్పి మనము విద్యార్థి విద్యార్థిని అంటాం కదా అవును అవును మహోదయ అట్లాగే కుశలిని వా అని అడగాలి స్త్రీలైతే పురుషులైతే కుశలీవా కుశలినీవా విద్యార్థిని అట్లానే కుశలీవా కుశలినీవా అని అడగాలి కుశలం అస్మి అస్తు దోషం నాస్తి కింటు కుశలీ అస్మి పుంలింగం కుశలిని అస్మి స్త్రీలింగం बहुवचनं वदतु कुशलिनी बहुवचनं किम् गृहिणी बहुवचनं किम् गृहिण्यः कुशलिनी बहुवचनं कुशलिन्यः कुशलिन्यः संहिता महोदये नमस्कारः नमस्कारं महोदय नमस्कारः महोदय नमस्कारः महोदय नमस्कारं नास्ति नमस्कारः जानकी प्रकाश महोदये नमस्कारः महोदये नमस्कारः स्त्रीलिंगं महोदय नमस्कारः पुंलिंगं नमस्कारः गुरुदेव नमस्कारः महोदये अद्य शुक्रवासरः यः श्वः परश्वः विरामः भवति श्वः शनिवासरः खलु परश्वः रविवासरः श्वः परश्वः विरामदिनानि पुनः सोमवासरे कक्षा भविष्यति किन्तु संभाषण अभ्यासं संभाषण अभ्यासं कर्तुम् इच्छन्ति चेत् अवश्यं संभाषण अभ्यासार्थे आगच्छन्तु चिन्ता नास्ति कक्षा नास्ति महोदय श्वः परश्वः कक्षा नास्ति अवगतं वा शनिवासरे विरामः सत्यं खलु महोदय सत्यं खलु महोदय शनिवासरे रविवासरे कक्षा नास्ति अस्तु महोदय शुभोदय महोदय शुभोदय महोदय
श्वः परश्वः कक्षा नास्ति, विरामः, किन्तु गृहकार्यं ददामि। अद्य भविष्यत्कालः भूतकालः पठामः। तदनन्तरं उत्तम गृहकार्यं ददामि। वाक्यरचना, भूतकालं, वर्तमानकालः, भविष्यत्कालः, वाक्यरचना वयं कुर्मः। गृहकार्य आधारेण वयं कुर्मः। अस्तु, अतः विरामः। तदनन्तरं प्रश्नपदानाम् उपयोगं करोतु, वाक्यनिर्माणं करोतु। अत्र पठति, कः पठति, किं पठति, कुत्र पठति, कदा पठति इत्यादि प्रश्नपदानि सन्ति खलु। प्रश्नपदानाम् उपयोगं कृत्वा वाक्यनिर्माणम्। अस्तु। कार्तिक महोदय नमस्कारः। श्रीलक्ष्मी महोदये नमस्कारः। नमस्कारः महोदय। शुभोदय महोदय। सुप्रभातं कार्तिक महोदय। नमस्कारः महोदय। नमस्कारः, सुप्रभातं। नमस्कारः। अल्पाहारं खादति वा महोदय, कार्तिक महोदय? हाँ महोदय। खादति वा? अल्पाहारं किम् अस्ति? हाँ? अल्पाहारं किम् अस्ति? अल्पाहारं। विस्मरति वा? हाँ? विस्मरति वा? अल्पाहारं। किमस्ति अल्पाहारः? इड्लीकं वा, दोशा वा, पूरी वा? दोसा। दोशा, उत्तमम्। अस्तु, इदानीं समयः। अहं प्रार्थनां करिष्यामि, अनन्तरं अस्तु।